अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्ब्रह्मसूत्रभाष्यरत्ने चतुर्थाध्यायस्य चतुर्थपादस्य षष्ठमधिकरणं प्रदीपाधिकरणम्। प्रदीपवदादेशस्तथा हि दर्शयति स्वाप्यसम्पत्योरन्यतरापेक्षमाविष्कृतं हि तन्वभावे सन्ध्यवदुपपत्तेः भावे जाग्रद्वत् इति सूत्रचतुष्टयात्मकम् इदं प्रदीपाधिकरणम्। आदौ अस्य अधिकरणस्य पारायणम्। सूचितं हि पूर्वत्र मुक्तात्मनोऽपि स्वेच्छया अनेकशरीरपरिग्रहणसामर्थ्येन व्यापकत्वं तदिह युज्यते न वेति विचार्यते। सर्वेषु लोकेषु कामचारो भवति इमान् लोकान् कामान्नि कामरूप्यनुसञ्चरन् इत्यादिषु मुक्तस्य परिच्छिन्नतया सञ्चारावगमात् न व्यापकत्वमुचितम्। अतः बहुशरीरपरिग्रहणं क्रमेणैव न युगपदिति पूर्वः पक्षः। सिद्धान्तस्तु प्रदीपवत्। यथा घटाद्यावृतस्य प्रदीपस्य घटाद्यावरणापाये तस्य एकदेशवर्तिनोऽपि स्वप्रभया अनेकप्रदेशेषु प्रवेशः, तथा परविद्याबलेन अविद्यारूपावरणापाये परमात्मसाधर्म्यं प्राप्तस्य एकदेशवर्तिनः एकस्यापि मुक्तात्मनः स्वप्रभारूपेण ज्ञानेन अनेकशरीरेष्वावेशः। यथा संकल्पम् आत्माभिमानानुगुणं व्यापकत्वं तथा हि दर्शयति श्रुतिः। बालाग्रशतभागस्य शतधा कल्पितस्य च भागो जीवः स विज्ञेयः स चानन्त्याय कल्पते इति। तथा स्मृतिश्च पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। अत्र मुक्तानां स्वेच्छयैव देहान्तरप्रवेशः, बद्धानां तु कर्माधीनतयैवेत्युभयेषां वैषम्यं विज्ञायते। स्वाप्ये सम्पत्योरन्यतरापेक्षमाविष्कृतं च ननु ब्रह्मप्राप्तस्य अन्तर्बाह्यज्ञानलोपमाह श्रुतिः। प्राज्ञेनात्मना सम्परिष्वक्तः न बाह्यं किञ्चन वेदनान्तरम् इति कथं तस्य ज्ञानरूपया प्रभया व्याप्तिरुच्यते इति न शङ्क्यम्। कथमिति चेत् तत्राह नेदं वेदनाभावबोधकं श्रुतिवचनं मुक्तविषयं, किन्तु बद्धजीवस्य अस्वाप्यसम्पत्योः बद्धजीवस्य स्वाप्यसम्पत्योः स्वाप्ययः सुषुप्तिः सम्पत्तिः मरणं च तयोर्मध्ये अन्यतरत्र भारतपौराणिकी भणितिः। अनिन्द्रिया निराहारा अनिस्पन्दाः सुगन्धिनः एकान्तिनस्ते पुरुषाः श्वेतद्वीपनिवासिनः। दृष्टावः पुरुषाः श्वेताः सर्वेन्द्रियविवर्जिता इति। देहेन्द्रियासु हीनानां वैकुण्ठपुरवासिनां न यत्र माया किमुता परे हरेरनुवृता यत्र सुरासुरार्चिताः श्यामावदाताः शतपत्रलोचनाः विषङ्गवस्त्राः
सुरुचः सुपेशसः अतीन्द्रिया निर्गतसर्वपापा निष्पन्दहीनाश्च सुगन्धिनश्च द्विबाहवः केऽपि चतुर्भुजाश्च श्वेताश्च केचिन्नवनीलदाभाः पद्मच्छदाक्षाः सममानगात्राः सुरूपदिव्यावयवाः सुसाराः विकीर्णकेशाश्च सदा किशोराः सद्भिश्च चिह्नैर्निखिलैरुपेताः सरोजरेखाङ्कितपाणिपादाः षडूर्मिहीना मिहिरातितेजसः सितांशुकाध्यानपराश्च सौम्याः कालोऽपि येभ्यो भयमेति नित्यम् सावर्णिरुवाच अतीन्द्रियानिरातङ्का अनिष्पन्दाः सुगन्धिनः के ते नरा कथं जातास्तादृशा का च तद्गतिः श्वेतद्वीपः पयोम्भोधौ वर्तते हि धरातले तद्वासिनामपि कथं प्रोक्तातीन्द्रियता त्वया ये ब्रह्मण्यक्षरे धाम्नि सच्चिदानन्दरूपिणी स्थिताः स्युश्चिन्मया मुक्तास्ते तथा स्युर्नहीतरे ये तं मे संशयं चिन्धि परं कौतूहलं हि मे त्वं हि सर्वकथाभिज्ञस्ततस्त्वमात्वाम् आश्रितोऽस्म्यहम् स्कन्द उवाच एकान्तोपासनेनैव प्राकल्पेषु रमापतेः ये ब्रह्मभावं सम्प्राप्ता अजरामरताङ्गताः अक्षराख्याः पुमांसस्ते श्वेतद्वीपेऽत्र धामनि सेवितुं वासुदेवं तं स्थिता देवर्षिणोक्षिताः प्राप्ते प्रलयकाले तु पुनश्चाक्षरधामनि स्थास्यन्ति ते स्वतन्त्राश्च कालमायाभयोज्झिताः इत्यादिषु ब्रह्मभावमुपगतानां मुक्तानाम् अदेहत्वं सदेहत्वं च निर्णीतम् एवं भगवद्धाम्नि मुक्तानां सशरीरत्वाशरीरत्वप्रकारं निरूप्य साम्प्रतं तेषां ततो अत्र आगमनप्रकारो वर्ण्यते तन्वभावे सन्ध्यवदुपपत्तेः भगवति परब्रह्मणि निष्कारणनिरवधिकनिरधियदयालुत्वाज्जनकल्याणनिष्पादनादिकार्यचिकीर्षावशतया तेन स्वस्थानादिह प्रेषितस्य यस्य कस्यचिन्मुक्तस्य तन्वभावे स्वेच्छोत्थसङ्कल्पसङ्गृहीतस्थूलशरीराद्युपकरणाभावेऽपि तत्सृष्टैस्तैरुपकरणैः तच्चिकीर्षितस्य जनकल्याणनिष्पादनादिकार्यस्योपपत्तेः सत्यसङ्कल्पोऽपि स्वयं तानि न सृजति एतद्दृढीकर्तुं सन्ध्यावदिति दृष्टान्तं बद्धपुरुषस्य स्वप्ने स्वकर्मफलभोगार्थं स्वान्तर्यामिणा समर्पितोपकरणमात्रपरतया योजयति यथा सन्ध्यो जाग्रत्सुषुप्त्योः सन्धिभावो यः स्वप्नः तत्तजातं यद्राज्याद्यल्पसुखं तस्य तत्सृष्टैः रथाद्युपकरणैरेव तस्य भोगोपपत्तिर्हि न तु स्वसृष्टैः तैः तद्वत् भावे जाग्रद्वत् मुक्तेष्वेकान्तोपासनेन
अपहृतपात्मत्वाद्यष्टभगवद्गुणाविर्भावोक्तेः इतरतदीयगुणाविर्भावोपलक्षणत्वात् आविर्भूत अपारकारुण्यवशतया भगवत्स्वरूपबोधनेन अनेकजननिःश्रेयसं विधातुं यः कश्चिन्मुक्तस्तदाशे तदाशेः यः कश्चिन्मुक्तः तदादेशमन्तरापि यदि कदाचित् ब्रह्मपुरादिह नियाय्या सति तदा स्वसङ्कल्पादेव स्वसृष्टदेवमनुष्यशरीराद्युपकरणभावेऽङ्गीकृते सति जाग्रद्वत् जागरितावस्थायां बद्धपुरुषस्य स्वसम्पादितोपकरणैः भोगवत् मुक्तोऽपि स्वसृष्टस्थूलशरीराद्युपकरणैः स्वाश्रित जनार्पितान् नानाभोगान् यथोचितं भुञ्जानः तेषां भगवत्स्वरूपबोधनाय स्वस्वधर्मपथे तदुपासनापथे च प्रवर्तयन् सन् तन्निःश्रेयसं विदधाति। किञ्च अपेक्षमेकापेक्षम् तथा हि नाहं खल्वयमेवं सम्प्रत्यात्मानं जानात्यहमहमस्मीति नो एवेमानि भूतानि इति सुषुप्तौ एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति न प्रेत्य संज्ञास्ति इति मरणे च अनया श्रुत्या तथैव तदाविष्कृतं हि ततो बद्धजीवविलक्षणतयाभिहितस्य मुक्तस्य सुषुप्तिमरणयोः नाज्ञत्वादिकं किन्तु अविद्यारूपमलतिरोधानेन नारायणोपासनेन च सर्वज्ञत्वादिगुणवैशिष्ट्यमस्ति। अतः न मुक्तात्मनि ज्ञानादिनिषेधसम्भवः इति निश्चीयते इति प्रदीपाधिकरणम्। मुक्तात्मनः स्वेच्छया अनेकशरीरपरिग्रहः सम्भवति इति पूर्वं सूचितम्। नाम पूर्वत्र अधिकरणेषु सः अर्थः उपपादितः। मुक्तात्मा स्वेच्छया अनेकशरीराण्यपि परिगृह्य अवाप्य जनकल्याणार्थं बहुधा प्रवृत्तः सन् कार्यं कर्तुं समर्थो भवति। तदर्थमेव भगवदादेशेन स्वतन्त्ररूपेण च सः भगवदधीनः सन्नेव अत्र आयाति। भगवदाधीन्यन्तु मुक्तात्मा कथमपि न तिरस्करोति। तदधीनो भवत्येव, तच्छरणागतः भवत्येव, तदर्पितः अस्त्येव। अतएव सः स्वीयैः गुणैः आविष्कृतस्वरूपः अपि अभवत्। स्वयं प्राज्ञः गुणाष्टकविशिष्टः, गुणाष्टकविशिष्टस्य
नाट्टके सत्यकामत्वमपि वर्तते, सत्यसङ्कल्पत्वमपि वर्तते। यथा संकल्पं करोति तथा भवितुमर्हति। अनेक शरीर परिग्रहादिकं कृत्वा शिष्टानां रक्षणं दुष्टानां च शिक्षणं कर्तव्यमापतति चेत् भगवदादेशेन भगवदनुवृत्त्या एव तत्कार्यं साधयति। अतः मुक्तात्मनोपि स्वेच्छया अनेक शरीर परिग्रह सामर्थ्यं वर्तते। मुक्तात्मा यथा परमपुरुषः व्यापकः तथा व्यापकः अपि भवति। स्वीयेन ज्ञानेनैव व्याप्तो भवति। अणुस्वरूपः अयं जीवः देहस्य कोणे स्थितः एव पूर्णशरीरे स्वीयेन ज्ञानेन यथा व्याप्तः तथा अयं मुक्तात्मा प्राज्ञः स्वस्वरूपेण अवस्थितः बद्धात्मापेक्षयापि व्यापकत्वं प्राप्नोति। यतोहि सर्वज्ञः परमपुरुषसदृशं सार्वज्ञं ये तस्मिन् आयाति व्यापकः भवति चेदेव तत्तादृशं सार्वज्ञं शक्यं भवति। अतः अयं जीवात्मा यद्यपि परमात्मा विभुरूपेण सर्वत्र व्याप्तः, जीवस्तु अणुः भवति चेदपि स्वस्वरूपेण स्वीयेन ज्ञानेन सर्वत्र व्याप्तो भवति। अतः व्यापकत्वं संगच्छते। तत्तादृशं व्यापकत्वं परमपुरुषसदृशं व्यापकत्वं एतस्य जीवस्य कृते युज्यते उत न इति इदानीं विचार्यते। तदर्थमेव इदं सिद्धान्तसूत्रं प्रदीपवत् इत्येवं रूपेण व्यापकत्वं संभवति प्रदीपवत्, व्यापकत्वं न संभवति इत्येवं रूपेण पूर्वः पक्षः। सर्वेषु लोकेषु कामचारो भवति, इमान् लोकान् कामान्नी कामरूप्यनुसञ्चरन्। सर्वेषु लोकेषु कामचारो भवति इत्येवोक्तं, सर्वत्र कामचारो भवति इति तु नोक्तं। लोकेष्वेव व्याप्तिः, सर्वत्र व्याप्तिः नास्ति। वाक्यं तु एवमेव अस्ति खलु। इमान् लोकान् कामान्नी कामरूप्यनुसञ्चरन् एतत् सामगायन्नास्ते। मुक्तस्य सञ्चारः अस्ति, लोकेष्वेव सञ्चारः। यदा कामयते तदानीं तत् कर्तुं शक्नोति। कामरूप्यनुसञ्चरं, कामरूपम् ईप्सितं स्वरूपम् अवाप्नोति, तदनुसृत्यैव तत्कार्यं करोति। अतः
सञ्चारः अस्ति परन्तु परिच्छिन्नसञ्चारः। परमपुरुषस्य एवं नास्ति, सर्वदा सर्वत्र सार्वकालिकरूपेण व्याप्तिः। एतस्य कृते तु यदा इच्छति तदा इत्येवं रूपेण परिच्छित्तिः भवति खलु। अतः परिच्छिन्नतया एव सञ्चारावगमात् भगवत्सदृशं व्यापकत्वं तु एतस्य कृते न उचितम्। स्वेच्छया अनेक शरीर परिग्रह सामर्थ्यमस्ति। स्वेच्छया यदा इच्छति तदा कामान्नी कामरूप्यनुसञ्चरन्, यदा कामनां करोति तदानीम् अपेक्षितं यथा कामं रूपम् अवाप्य तत्र सञ्चारं करोति। मनुष्यलोके मनुष्यशरीरमवाप्य, देवलोके देवलोकशरीरमवाप्य, कैलासलोके तत् अपेक्षितशरीरमवाप्य, गन्धर्वलोके गन्धर्वशरीरमवाप्य इति यत्र अपेक्षते तत्र इति खलु भवति। अतः अपेक्षितक्रमेण कामान्नी कामरूप्यनुसञ्चरन् इत्युक्तत्वात्। एकं क्षणम्। अतः यत् परिच्छिन्नतया सञ्चार अवगमात् व्यापकत्वं न उचितम्। अतः बहुशरीरपरिग्रहमपि सम्भवति, परन्तु क्रमेण यथा इच्छति तथा तच्छरीरमवाप्नोति, तत्कार्यं करोति, अनन्तरं तच्छरीरमवाप्नोति। नाम परिच्छिन्नत्वं वर्तते, न युगपद् अनेकशरीरपरिग्रहः। यथा परमपुरुषः अनेकशरीरं परिगृह्य सर्वत्रापि व्याप्तः अन्तर्यामिरूपेणापि भूत्वा तस्य सञ्चालनमपि कुर्वन् सर्वदा सर्वशरीरं परिगृह्य भवति, तथा तु एषः न भवितुमर्हति। अतः युगपद् अनेकशरीरपरिग्रहादिरूपव्यापकत्वं यत् परमपुरुषस्य कृते एव सम्भवति तत्तु एतस्य कृते न। अतः व्यापकत्वं यद्वर्तते तत् परिच्छिन्नमेव व्यापकत्वं एतस्य। अपरिच्छिन्नं भगवत्सदृशं व्यापकत्वं तु एतस्य कृते यद्यपि युगप अनेकशरीरपरिग्रहसामर्थ्यं वर्तते चेदपि न सम्भवति। इत्येवं प्रबले पूर्वपक्षे प्राप्ते उच्यते सिद्धान्तः। सिद्धान्तिनस्तु वदन्ति किमिति प्रदीपवदादेशः। अस्य जीवस्य व्यापकत्वं व्याप्तिः प्रदीपवद्भवति भोः। यावत्पर्यन्तम् आवरणं तावत्पर्यन्तं प्रदीपस्य प्रभायाः व्याप्तिः तत्र न भवति। आवरण अपगमे सति प्रदीपः स्वतन्त्ररूपेण तत्र सर्वत्रापि व्याप्तो भवति। यावत्पर्यन्तं एतस्य जीवात्मनः कृते प्रारब्धकर्मरूपम् आवरणमासीत् तावत्पर्यन्तम् एतस्य तादृशी व्याप्तिः नासीत्। यदा च प्रारब्धकर्मादिकं सर्वं नष्टं शुद्धः अभवत् एषः, तदानीं तु एतदीया व्याप्तिः स्वतन्त्ररूपेण यत्र क्वापि अपेक्षितं तत् सर्वत्रापि व्याप्तो भवति। अतः प्रदीपवत् एतस्य व्याप्तिः इति तु श्रुतिः आदिशति। प्रदीपवत् जीवस्य मुक्तावस्थायां व्याप्तिः
इति आदेशः। तथा हि श्रुतिः दर्शयति। घटाद्यावृतस्य प्रदीपस्य, घटाद्यावरणं, घटस्य अन्तः दीपः दत्तः स्थापितः, तस्य घटस्य आवरणेन बहिः स च प्रकाशः न गच्छति। घटाद्यावरण अपाये घटरूपस्य आवरणस्य निस्सरणे सति आवरणात् बहिः सर्वत्रापि एकस्य एकदेशवर्तिनोऽपि तस्य प्रदीपस्य व्याप्तिः स्वप्रभया अनेकप्रदेशेषु प्रवेशः। तथा परविद्याबलेन, तथा एतस्य जीवस्य कृतेपि उपासनाबलेन, परविद्याबलेन, 32 ब्रह्मविद्याबलेन, परमपुरुषस्य उपासनबलेन, परमपुरुषस्य नित्यनिरन्तर अनुसन्धानबलेन किं भवति? परविद्याबलेन अविद्यारूपम् आवरणम् अपगतं भवति। कर्मरूपम् आवरणम् अपगतं भवति। अपाये आवरण अपाये, अविद्यारूप आवरण अपाये परमात्मसदृशः भवति, तत्समानधर्मः भवति। परमात्मसाधर्म्यं परमात्मसमानधर्मतां प्राप्तः अयं तत्तादृश परमात्मसधर्मतां प्राप्तस्य एतस्य जीवस्य मुक्तात्मनः एकदेशवर्तिनः अपि, यद्यपि अणुः अयं जीवात्मा एकदेशे एव वर्तते, परमपुरुषः विभुः सर्वत्र वर्तते, सर्वव्याप्तः, एकदेशवर्तिनोऽपि एतस्य प्रदीपवत्, प्रदीपः यथा स्वप्रभया व्याप्तिं प्राप्नोति, यथा च एषः बद्धः अपि जीवः शरीरस्य एकस्मिन् अंशे एव विद्यमानः अणुरूपेण समस्तं शरीरं स्वीयेन ज्ञानेन व्याप्य पादे मे वेदना, शिरसि मे वेदना इत्यादि रूपेण तत्र तत्र विद्यमानां वेदनाम् अवगच्छति। तद्वत् अयं जीवः आवरण अपायात् सर्वत्र व्याप्तो भवति। स्वप्रभया अनेकप्रदेशेषु प्रवेशः। परविद्याबलेन आवरण अपाये परमात्मसाधर्म्यं प्राप्तस्य एकदेशवर्तिनः, एकस्यापि मुक्तात्मनः, एकदेशवर्ती एक एव मुक्तात्मा, अणुस्वरूपः एव मुक्तात्मा, तथापि तस्य प्रभारूपेण ज्ञानेन, यथा दीपस्य प्रभा भवति तत्सदृशप्रभास्थाने एतस्य ज्ञानं भवति। अतः ज्ञानेन अनेकशरीरेषु प्रवेशः आवेशः, अनेकेषु, एकस्मिन्नेव शरीरे इति न, अनेकेषु शरीरेषु आवेशः भवति। आसमन्तात् विशति इत्यर्थः। परमपुरुषस्तु सर्वत्र पूर्वमेव सर्वत्र व्याप्तः वर्तते, जीवस्तु आसमन्तात् विशेषेण प्रवेशं प्राप्नोति स्वीयेन ज्ञानेन। अत एव एषः परमात्मसमानधर्मः परमपुरुषसदृशसर्वज्ञः अपि भवति। एषः तत्सदृशसत्यसङ्कल्पः अपि भवति। प्रभारूपेण ज्ञानेन अनेकशरीरेषु आवेशः, जीवस्य आवेशः भवति। परमात्मनस्तु सर्वत्र स्थितिरेव भवति इति विशेषः। यथा संकल्पम् आत्माभिमानानुगुणं व्यापकत्वं तथा हि यथा संकल्पम् आत्माभिमानानुगुणं व्यापकत्वम्। आत्मनः अभिमानं यथा भवति तथा व्याप्ति।
यथा पितुः स्वपुत्रे अभिमानाद्व्याप्तिः भवति तत्र यथा एकस्य श्रीमान् पुरुषस्य स्वीये ऐश्वर्ये व्याप्तिः भवति, आत्माभिमानानुगुणा व्याप्तिः भवति। तदैश्वर्यं परित्यज्य कदापि न भवति, कुत्रापि न गच्छति, तत्परिरक्षणे एव निरतो भवति, तदेकचित्तः भवति। आत्माभिमानं यत्र भवति तदनुगुणत्वेन रूपेण भवति। दारा पत्नी पुत्रादिषु अपि तादृशी भावना अभिमानविशेषः भवति। अतः पुत्रात्माभिमानिनः, दारात्माभिमानिनः, धनात्माभिमानिनः, स्थानात्माभिमानिनः, सिंहासनाधिपत्य आत्माभिमानिनः, गादीपतित्वाभिमानिनः अन्यस्मै कदापि अधिकारमेव न यच्छन्ति, एवमेव अनुवर्तन्ते। अभिमानं तादृशं न गच्छति। अतः उपपादयति, यथा अभिमानं तथा भवति। अत्रापि एषः मुक्तात्मा स्वसङ्कल्पानुगुणम् आत्माभिमानं प्राप्नोति, तत्र व्याप्तो भवति। आत्माभिमानानुगुणं व्यापकत्वम्, आत्माभिमानानुगुणं व्यापकत्वमेव श्रुतिरपि दर्शयति। तथा हि दर्शयति बालाग्रशतभागस्य शतधा कल्पितस्य च भागो जीवः स विज्ञेयः। तादृशसूक्ष्मरूपेण विद्यमानः सः जीवः, तस्य षष्ठतमो भागः जीवः इत्येवं रूपेणापि अपरत्र। जालसूर्यमरीचिस्थं यत् सूक्ष्मं दृश्यते रजः, तस्य षष्ठतमो भागः जीवः। तादृशः जीवः सूक्ष्मः कथम् आनन्त्याय कल्पते? अन्तपरिमितं परिपूर्णमपि अवगत्य व्याप्य स्थातुमपि उपकल्पितो भवति, समर्थो भवति। तावत् किम्? शुकदेवः पुत्रेति तन्मयतया तरवोऽभिनेदुः। तन्मयत्वं प्राप्नोति चेत्, तदभिमानं तत्र भवति चेत्, तदानीं तद्रूपतां प्राप्नोति। अतः मुनिः सर्वभूतहृदयः, सर्वत्रापि अभिमानं भवति। भूतसामान्यमपि उज्जीवनं प्राप्नुयात्, यथा परमपुरुषः भगवान् सर्वेषामपि उज्जीवनम् अणुरेणुतृणकाष्ठादिषु सर्वत्रापि उज्जीवनं कामयते। तथा एषः मुक्तात्मा सर्वभूतसुहृद् भवति, सर्वभूतहृदयः भवति। अतः सर्वभूतहृदयं तं मुनिम् आनतोऽस्मि। नमनं प्रणामः नमस्कारः तदर्थमेव, यतोहि तदीयम् अभिमानम् इत्याकारकं सर्वविषयकं भवति, समानरूपेण भवति। यथा परमपुरुषः समस्वभावः, तथा एषः साधुपुरुषः मुक्तात्मसदृशः एषः भवति। मुक्तात्मा एव अत एव एवं रूपेण सर्वभूतसुहृद्भूत्वा अत्र मुनिरूपेण समागतः। तादृशं मुनिम् अहं प्रणमामि इति खलु भक्ति। अतः मुक्ताः
स्वकीय इच्छया एव देहान्तरेषु प्रविश्य अवतारादिकमपि अवाप्य तत्र तत्र भूत्वा तेषां सर्वेषाम् अस्मत्सदृशानां च बद्धानाम् उज्जीवनार्थं कल्याणार्थं जनसेवार्थं सिद्धाः भवन्ति। स्वेच्छयैव देहान्तरप्रवेशः, बद्धानां तु स्वेच्छया देहान्तरप्रवेशो न भवति, प्रारब्धकर्मानुगुणदेहान्तरप्रवेशः। बद्धानां तु कर्माधीनतया एव इति उभयेषां बद्धमुक्तात्मनां वैषम्यं विषमता विलक्षणता विज्ञायते। कर्माधीनतया बद्धानां देहान्तरप्रवेशः, स्वेच्छया देहान्तरप्रवेशः मुक्तात्मनाम् इति उभयोः आत्मनोः मध्ये देहान्तरप्रवेशे वैलक्षण्यं वर्तते। अतः मुक्तात्मनां व्यापकत्वम् इत्याकारकं तु अस्ति एव। अनेक शरीर परिग्रह सामर्थ्येन व्यापकत्वं वर्तते। ननु ब्रह्मप्राप्तस्य अनन्तरबाह्यज्ञानलोपमाह श्रुतिः। पश्यतु, एषः मुक्तात्मा सर्वज्ञो भवति, सर्वशक्तो भवति, सर्वत्र व्याप्तो भवति इत्यादिकं तु उच्यते। परन्तु एकत्र एषः मुक्तात्मा आन्तरमपि न जानाति बाह्यमपि न जानाति इति खलु वक्ति। न बाह्यं किञ्चन वेदनान्तरं प्राज्ञेनानेन सम्परिष्वक्तः। प्राज्ञेन आत्मना सम्परिष्वक्तः परमपुरुषः प्राज्ञः तं येषः आलिङ्गति प्राप्नोति मुक्तो भवति परमपुरुषलोकमधितिष्ठति परमात्मानं प्राप्नोति। तदानीं न बाह्यं किञ्चन वेदनान्तरम्, अन्तर्ज्ञानमपि नास्ति बाह्यज्ञानमपि नास्ति इति खलु वक्ति। तर्हि सर्वज्ञो भवति इति कथं युज्यते? सर्वज्ञो भूत्वा सर्वत्र व्याप्तो भवति इत्येतत् कथं युज्यते? अतः आक्षेपं करोति। ब्रह्मप्राप्तस्य अन्तरबाह्यज्ञानलोपमाह श्रुतिः प्राज्ञेनात्मना सम्परिष्वक्तः न बाह्यं किञ्चन वेदनान्तरम् इति। कथं तस्य ज्ञानरूपया प्रभया व्याप्तिः? किमपि न जानाति चेत् ज्ञानरूपया प्रभया व्याप्तिः इत्येवं रूपेण कथमुच्यते इति न शङ्क्यम्। तर्हि कथं तत् कथमिति चेत् तत्राह नेदं वेदनाभावबोधकं श्रुतिवचनं मुक्तविषयम्। किन्तु बद्धजीवस्य स्वाप्ययसम्पत्त्योः मध्ये स्वाप्ययसम्पत्त्योः मध्ये अन्यतरत्र भारतपौराणिकी भणितिः। इदं
वेदनाभावबोधकं श्रुतिवचनं नास्ति न बाह्यं किंचन वेदनान्तरम् इति चेत् किमपि न जानन्ति एते तर्हि सर्वज्ञाः कथम्? किमपि न जानन्ति इति चेत् वेदना अभावः ज्ञानाभावः इति भवति। ज्ञानाभावबोधकं श्रुतिवचनमिदं न मुक्तविषयमिदं। तर्हि किं? बद्धजीवस्य स्वाप्ययसम्पत्योः मध्ये अन्यतरत्र भारतपौराणिकी भणितिः। वेदनाभावबोधकं श्रुतिवचनमिदं नास्ति। प्राज्ञेन आत्मना सम्परिष्वक्तः चेत् बाह्यं किंचन न वेद आन्तरं किंचन न वेद इत्येवं रूपेण वक्ति। तत्र सुषुप्तिः एवञ्च सम्पत्तिः। सुषुप्तिः एव स्वाप्ययः इत्युच्यते। स्वस्मिन् अप्ययः, स्वस्मिन् लयः। सम्पत्तिः नाम सम्यक् आपत्तिः आसमन्तात् प्राप्तिः, परमपुरुषस्य प्राप्तिः, मरणम्। न बाह्यं किंचन वेदनान्तरमिति चेत् सुषुप्तौ यथा एषः बहिर्ज्ञानमपि न प्राप्नोति अन्तर्ज्ञानमपि न प्राप्नोति, स्वस्मिन्नेव लीनो भवति, स्वामेव अवगच्छति, भगवदधीनः सन् स्वयं यथा संकल्पं करोति तथा अवगमनशक्तो भवति। बहिर्विद्यमानं ज्ञानादिकं न प्राप्नोति। मरणावस्थायामपि बाह्यं न किंचन वेदनान्तरम्। यथा सुषुप्तौ मरणे च अन्यतरम् एकस्मिन् एतस्य स्थितिः भवति तथा भवति। सुषुप्तो भवति, सुप्तो भवति, स्वप्नावस्थायामपि किञ्चित् जानाति, स्वाप्निकम् अनुभवादिकं भवति। स्वप्नावस्थामपि अतीत्य सुषुप्त्यवस्थां प्राप्नोति चेत् किमपि नावगच्छति, स्वस्मिन्नेव लीनो भवति, जोग् भवति इत्येतदर्थे उक्तं तत्। अतः सुषुप्त्यवस्थायां सम्पत्त्यवस्थायां च यादृशी स्थितिः एतस्य तत्सदृशी स्थितिः एतस्य कृते भवति इत्येतदुपपादयितुमेव उक्तं न बाह्यं किंचन वेदनान्तरमिति। जीवस्य कृते ज्ञानाभावः इति अभिप्रायेण नोक्तं तद्वचनम्। अतः तयोर्मध्ये अन्यतरत्र अवबोधकम् इदं वचनं। तत् कथं ज्ञायते इति चेत् भारतस्य महाभारतस्य पुराणोक्तस्य वचनादिकम् अत्र प्रमाणरूपेण भवति, तदपि अत्र उद्धृत्य दर्शयति। कथं भवन्ति एते? न बाह्यं किंचन वेदनान्तरम्। एतावत्पर्यन्तं बद्धावस्थायाम् आसन्, सशरीराः आसन्, इन्द्रियादिकमासीत्, बुभुक्षा, दाहः इत्यादिकं सर्वमासीत्। इदानीं तत् किमपि नास्ति।
अतः एतस्याम् अवस्थायाम् एते न बाह्यं किञ्चन वेदनान्तरम् इति रूपेण भवन्ति। सुषुप्तौ यथा भवन्ति सम्पद्यवस्थायां च यथा भवन्ति तथा भवन्ति इत्यभिप्रायः। कथम्? अनिन्द्रिया निराहाराः, बुभुक्षा एव नास्ति, आहारस्य विषयेपि अभिप्रायो नास्ति। अनिस्पन्दाः, स्पन्दोऽपि न भवति, एकदृष्ट्या भवन्ति, गम्भीरा भवन्ति, तदेकचित्ताः भवन्ति, परमपुरुषैकचित्ताः भवन्ति। अतः इतस्ततः चाञ्चल्यं स्पन्दादिकमपि न भवति। अनिस्पन्दाः सुगन्धिनः, परमपुरुषगन्धः, तद्विना अन्यत् किमपि नास्ति। सुगन्धिनः इमे, एक एव अन्तः परमपुरुषः एव, अतः एकान्तिनः ते पुरुषाः। कीदृशाः इमे? विभिन्नवर्णद्वीपवासिनः न भवन्ति, शुद्धसत्त्वमयद्वीपवासिनः भवन्ति। श्वेतद्वीपवासिनः इमे मुक्तात्मानः। दृष्टाः वः पुरुषाः श्वेताः, सर्वेन्द्रियविवर्जिताः। वह पुरुषाः आस्माकीनाः इमे पुरुषाः, श्वेताः, सर्वेन्द्रियविवर्जिताः, इन्द्रियादिकं नास्ति। देहेन्द्रियासु हीनानां, स्पष्टं वचनं। देहः इन्द्रियम्, असु नाम प्राणः, तद्विहीनाः इमे वैकुण्ठपुरवासिनः, नाम तदधीनाः न भवन्ति इत्यर्थः। इन्द्रियादिकमस्ति चेदेव तत्र भवन्ति इति न। सर्वमपि दिव्यम् इत्येवं रूपेण अतः उच्यते। इदम् इत्थम् एवमेव भवितव्यम् इत्यपि न। तादृशाः इमे वैकुण्ठपुरवासिनः। कुतः? अपरं वचनं दर्शयति। यतोहि तत्र वैकुण्ठे न माया, माया एव नास्ति चेत् किमुत अपरे? किमुत अपरे हरेः अनुव्रताः देवाः, तदनुचारिणः देवाः अपि न भवन्ति तत्र। हरेरनुव्रता यत्र सुरासुरार्चिताः श्यामावदाताः, न यत्र माया किमुता परे, केवलं हरेरनुगामिनः एव तत्र भवन्ति। हरेरनुगामिनः देवाः सुरासुरार्चिताः, असुराः अपि अर्चनं कुर्वन्ति, सुराः अपि अर्चनं कुर्वन्ति, देवाः अपि अर्चनं कुर्वन्ति। तादृशाः मुक्ताः ते एव तत्र वर्तन्ते। श्यामावदाताः, शतपत्रलोचनाः, श्यामसुन्दराः, शतपत्रलोचनाः, कमलसदृशलोचनाः, पुण्डरीकनयनाः इत्यर्थः। सुसुन्दराः, पिशङ्गवस्त्राः, यथा पीताम्बरादिकं वस्त्रादिकं शोभायमानं भवति तत्तादृशवस्त्रभूयुष्टाः, सुरुचः, उत्तमकान्तिशीलाः, सुपेशसः, तत्कान्त्या जाज्वल्यमानरूपेण विद्यमानाः। इन्द्रियादिकमपि अतिरिच्य भवन्ति, इन्द्रियाधीनाः न इति तात्पर्यम्। बद्धावस्थायाम् इन्द्रियाधीनत्वम्, इदानीम् इन्द्रियाधीन्यं नास्ति, इन्द्रियं भवति, परन्तु तदधीनदर्शनं, तदधीन आघ्राणं, तदधीनरसास्वादः, तदधीनं श्रवणम् इत्येवं रूपेण नास्ति।
यतोहि कर्मसम्बन्धः एव नास्ति खलु, पापमेव नास्ति, पापसम्बन्धविहीनाः निर्गतसर्वपापाः निष्पन्दहीनाश्च सुगन्धिनश्च। निःशेषस्पन्दादिकं चेष्टादिकम् इतस्ततः गमनादिकं तादृशं चाञ्चल्यादिकं यदासीत् तत्सर्वमपि इदानीम् ईषदपि न भवति, तद्विहीनाः सुगन्धिनश्च। सुष्ठुगन्धः, दुर्गन्धस्य प्रसक्तिरेव न भवति। द्विबाहवः, इच्छानुगुणं केचन चतुर्भुजाः, श्वेताः श्वेतवर्णाः, केचन नीललाभवर्णाः, कमलसदृशवर्णयुक्ताः, कान्तिमन्तः इत्यर्थः। नीललाभाः, कमल आभाः, पद्मच्छदाक्षाः, पद्मच्छदं यद्वर्तते तत्सदृश अक्षि इन्द्रियं चक्षुरिन्द्रियं तादृशाः कमलपत्रलोचनाः इत्यर्थः। सममानगात्राः, गात्रं शरीरं यद्वर्तते तत् सर्वमपि समविभक्ताङ्गः इति यथा श्रीरामचन्द्रस्य कृते उपवर्णनमासीत् तत्तादृश सममानगात्राः। गात्रस्य मानादिकमपि समं विषमं न भवति। कदाचित् हस्तः दीर्घः, कदाचित् कुत्रचित् अङ्गुली दीर्घा वर्तते, कदाचित् कुत्रचित् शिरः दीर्घो वर्तते, एवमपि न। सौन्दर्यस्य कृते एतादृशस्य शरीरस्य कृते यादृशं हस्तादिकं भवितव्यं तादृशमेव तन्मानमेव भवति, एवं रूपेण विद्यमानः सुसुन्दरः। सुरूपदिव्यावयवाः, रूपमपि सुष्ठु, अवयवादिकमपि सुष्ठु, दिव्य अवयवादिकं, किमपि कर्मसम्बद्धम् अवयवादिकं न। दिव्यावयवाः सुसाराः, सुष्ठु सारः येषां ते सुसाराः। अन्यभावविशेषः एव नास्ति। विकीर्णकेशाः, केशादिकं किञ्चित् किञ्चित् तत्र विकीर्णं, कथमिति चेत् यथा किशोरस्य कृते एवं भवति तथा। अतः मुखारविन्दादिकमपि निखिलमपि किशोरवदेव भवति। सदा किशोराः, सदा षोडशवर्षीयाः इत्यर्थः, एवमेव भवन्ति। सद्भिश्च चिह्नैः, सत्पुरुषाणां यत् चिह्नं भवितव्यं, सात्विकानां यत् चिह्नं भवितव्यं, तत्तादृशचिह्नैः एव एते उपेताः भवन्ति। तद्विना अधममध्यमपुरुषचिह्नादिकं कदापि न भवति। एवं रूपेण विद्यमानाः इमे मुक्तात्मानः। निखिलैः अपि सद्भिः चिह्नैः उपेताः सरोजरेखाङ्कितपाणिपादाः। कमलसदृशरेखादिकं सर्वत्रापि तैः रेखाभिः अंकितपादाः, चिह्नितपादाः, चिह्नितहस्ताः, पाणिपादाः। ऊर्मिहीनाः, षडूर्मयः, कामक्रोधमोह मदमात्सर्यरूपेण विद्यमान ऊर्मिरहिताः। मिहिरातितेजसः,
अतितेजसः मिहिरातितेजसः वराहमिहिरः इत्युच्यते। किरणाद्यपेक्षयापि कान्त्यपेक्षयापि अत्यधिक तेजस्विनः तादृशैः तेजोभिः युक्ताः सितांशुकाः सदा श्वेतवस्त्रधारिणः सदा ध्यानपराः विभिन्नवर्णादिकं एतेषां कृते न रोचते एव सदा श्वेतवस्त्रधारिणः अन्यान्यवर्णादिकमपि एतेषां सविधे आगत्य श्वेतिमामेव आप्नुवन्ति नाम तत्तादृश दीप्तिमन्तः भवन्ति इत्यर्थः। ध्यानपराः सौम्याः सदा सुमनसः इत्यर्थः। सौम्यभावः कदापि कोपः अन्यत् किमपि न, यतोहि षडूर्मयः षडूर्मिरहिताः इमे अतः षडूर्मिहीनाः अतः सौम्याः। कालः अपि एतस्य समीपं कदापि न याति। कालः अपि भयमेति नित्यं भयं प्राप्नोति कालः। सदा षोडशवयस्काः सदा मुखारविन्दादिकं बालवदेव भवति, किशोरमुखाः एव भवन्ति। अतः कालः अपि एतेषां समीपम् आगन्तुं बिभेति, नाम कालप्रभावविहीनाः इत्यर्थः। कालोऽपि येभ्यो भयमेति नित्यम्। तत्रैव सावरण्यः उवाच किमिति एते मुक्तात्मानः कीदृशाः अतीन्द्रियाः निरातङ्काः अनिष्पन्दाः सुगन्धिनः तदेव उपपादयति। इन्द्रियाधीन्यं नास्ति, आतङ्कः एव न भवति। टेन्शन् फ्री लैफ्। टेन्शन् फ्री किमर्थमिति चेत् तेषां कृते निष्पन्दो न भवति, अनिष्पन्दाः, चाञ्चल्यं नास्ति। येषां चाञ्चल्यं तेषां कृते एव आतङ्कः भवति, अधिकाधिकः आतङ्कः। एकस्मात् अपरम् अपरस्मात् अन्यत् एवं रूपेण आतङ्कादिकमेव वर्धते। निष्पन्दता नास्ति, चाञ्चल्यं नास्ति, अनिष्पन्दाः अतः निरातङ्काः सुगन्धिनः सदा सुवासाः। सुष्ठुवासना गन्धः येषां ते सुगन्धिनः। के ते नराः कथं जातास्तादृशाः का च तद्गतिः श्वेतद्वीपः पयोम्भोधौ वर्तते हि धरातले तद्वासिनामपि कथं प्रोक्तातीन्द्रियता त्वया। के ते नराः कथं जाताः ते नराः श्वेतद्वीपवासिनः तद्गतिः का सचत् श्वेतद्वीपः खलु अम्भसः मध्ये भवति। सामान्यम् अम्भः न पयोम्भः क्षीराब्धिः। क्षीराब्धौ एव धरातले एव वर्तते अयं श्वेतद्वीपः। तत्र विद्यमानाः नराः के
तद्वासिनां श्वेतद्वीपवासिनाम् अतीन्द्रियता त्वया कथं प्रोक्ता? धरातले एव वर्तते। तद्वासिनामपि कथं प्रोक्ता अतीन्द्रिया त्वया? अतीन्द्रिया निरातङ्का अनिष्पन्दा सुगन्धिनः इति उच्यते खलु। तत्सर्वं कथमुच्यते? धरातले एव एकस्मिन् कोणे क्षीराब्धौ श्वेतद्वीपे वर्तन्ते इमे। तर्हि आतङ्कादिराहित्यं कथं भवेत्? अतीन्द्रियत्वं कथं भवेत्? अनिष्पन्दत्वं वा कथं स्यात्? ये ब्रह्मण्यक्षरे धाम्नि सच्चिदानन्दरूपिणी स्थिताः स्युश्चिन्मया मुक्ताः ते तथा स्युर्नहि इतरे। ब्रह्मणि अक्षरे धाम्नि ये भवन्ति, मोक्षलोके ये भवन्ति, ते एव अतीन्द्रियाः, ते एव चिन्मयाः ज्ञानमयाः मुक्ताः भवितुमर्हन्ति। अतः सच्चिदानन्दरूपिणि परमपुरुषे ये स्थिताः ते एव स्युः मुक्ताः, चिन्मयाः स्युः, अतीन्द्रियाः स्युः, निरातङ्काः स्युः, अनिष्पन्दाः स्युः। तदन्ये तु श्वेतद्वीपवासिनः इत्यादयस्तु न हि एवं रूपेण भवितुमर्हन्ति। अतः एतद्विषये विद्यमानं संशयं मत्कृते छिन्धि विनाशय। तत्र मत्कृते कुतूहलता वर्तते। परं कौतूहलं हि मे। एतद्विषये अहं तु आश्चर्यम् अनुभवन् वर्ते। अतः मे त्वं हि सर्वकथाभिज्ञः, ततः त्वामाश्रितोऽस्म्यहम्। त्वमेव खलु सर्वकथाभिज्ञः, अतः त्वामेव आश्रित्य अहम् आगतोऽस्मि। कृपया मत्कृते अनुगृहाण इति प्रार्थनां करोति। तदानीं स्कन्दः उवाच एकान्तोपासनेनैव प्राकल्पेषु रमापतेः ये ब्रह्मभावं सम्प्राप्ताः अजरा अमरतां गताः। एकान्तोपवासनेनैव रमापतेः एकान्तोपवासनेनैव प्राकल्पेषु, कल्पस्य आरम्भादेव एते रमापतेः एकान्तोपासने एव वर्तन्ते। एकान्तोपासने विद्यमानाः सन्तः ब्रह्मभावं प्राप्ताः। ब्रह्मभावः प्राप्तः, अतः अजरामरत्वम् आगतम्। न जरा न मरणं, नित्याः भवन्ति। एते अक्षराख्याः पुमांसः, अक्षरशब्देन उच्यमानाः इमे पुमांसः श्वेतद्वीपे अत्र धामनि एते भवन्ति। एते श्वेतद्वीपे एतस्मिन् विद्यमानाः सन्तः वासुदेवं तं भजन्ते। सेवितुं वासुदेवं तं देवर्षिगणोक्षिताः। देवर्षिगणेक्षिताः एते तत्र भवन्ति श्वेतद्वीपे। प्रलयकाले प्राप्ते तु पुनः अक्षरधामनि स्थास्यन्ति। ते स्वतन्त्राश्च कालमायाभयोज्जिताः, कालभयोज्जिताः, मायाभलोज्जिताः। कालसम्बन्धोऽपि नास्ति, मायासम्बन्धोऽपि नास्ति, तत्तादृशस्वरूपेण विद्यमानाः इमे।
प्रलयेतु पुनश्च अक्षरधामनि स्थास्यन्ति ते स्वतन्त्राश्च कालमायाभयोज्झिताः इत्यादिषु ब्रह्मभावमुपगतानां मुक्तानाम् अदेहत्वं सदेहत्वं च निर्णीतम्। एते यदा इच्छन्ति तदा देहं प्राप्नुवन्ति, यदा न इच्छन्ति तदानीं देहस्य अपेक्षा न भवति। तदेव खलु सत्यसङ्कल्पत्वं सर्वज्ञत्वं च। एवं भगवद्धाम्नि मुक्तानां सशरीरत्व अशरीरत्व प्रकारं निरूप्य मुक्तानां कृते सशरीरत्वमपि वर्तते अशरीरत्वमपि वर्तते। साम्प्रतं तेषां ततो अत्र आगमनप्रकारः उच्यते। तस्मात् अत्र पुनः आयान्ति खलु ते मुक्तात्मानः। किमर्थमागच्छन्ति कथमागच्छन्ति इति चेत् तद्वक्ति। तन्वभावे सन्ध्यवदुपपत्तेः भगवति परब्रह्मणि निष्कारणनिरवधिकातिशय दयालुत्वाज्जनकल्याणनिष्पादनादि कार्यविचिकीर्षावशतया परब्रह्मणि परमपुरुषे निरवधिकातिशय दयालुत्वात् जनकल्याणनिष्पादनादि कार्यविचिकीर्षावशतया परमपुरुषः यथा किमपि स्वकीयं किमपि स्वार्थं विहाय केवलं दयालुत्वात् दयालुत्वमिति चेत् दया वात्सल्यभावः भक्तविषये वात्सल्यं भक्तरूपेण विद्यमाने जने वात्सल्यं प्राप्य दयालुत्वं प्राप्य तद्दयालुत्वं च निरवधिकातिशयदयालुत्वम्। अस्माकमपि दयालुता आयाति कदाचित्, परन्तु स्वार्थान्तर्निहितदयालुत्वं तत्। आस्माकीनं किमपि प्रयोजनम् अन्तर्निहितं भवति आस्माकीनदयालुतायां परमपुरुषदयालुतायां एव न भवति। तत्तदयालुतायां कारणमपि नास्ति, निष्कारणदयालुत्वम्। अस्मत्कृते दयालुता आयाति स्वपुत्रत्वात् पुत्रे दयालुता वात्सल्यं, स्वभ्राता इति कृत्वा तत्र वात्सल्यं, स्वकीयं गृहमिति वात्सल्यं। परमपुरुषस्य कृते किमपि न एवं, कारणमेव नास्ति। कारणविरहितदयालुत्वं, निरवधिक अतिशयदयालुत्वं, तादृशं दयालुत्वं वर्तते चेदेव जनकल्याणपरं कार्यं कर्तुमर्हति। स एव जनकल्याणकरणयोग्यः परमपुरुषः। अतः दयालुत्वादेव हेतोः जनकल्याणनिष्पादनादि कार्यविचिकीर्षवावशतया। विचिकीर्षति, विशेषेण कर्तुमिच्छति, कार्यं कर्तुमिच्छति। जनकल्याणनिष्पादनकार्यं कर्तुमिच्छति, अतः आयाति। कस्मात्? स्वस्थानात् आयाति। स्वस्थानात् जनकल्याणादिरूपं कार्यं कर्तुमेव परमपुरुषेण अयं प्रेषितः अपि भवति।
यतोहि परमपुरुषः एव तत्तादृशं सङ्कल्पमपि एतस्मिन् उत्पादयति। अतः स्पष्टयति स्वस्थानात् इह प्रेषितस्य यस्य कस्यचिन्मुक्तस्य, स्वस्थानात् प्रेषितः अयं मुक्तः, तादृशस्य अस्य तन्वभावे स्वेच्छोक्त संकल्प संगृहीत स्थूल शरीराद्युपकरणाभावेपि तत्र तनुः शरीरं भवेदेव इति नापेक्षा। जनकल्याण निष्पादन कार्यं भवितव्यं तदर्थमेव आयाति खलु। अतः स्थूल शरीराद्युपकरणमपि भवितव्यमित्यपि न, तदभावेपि तत्सृष्टैः तैः उपकरणैः तच्चिकीर्षितस्य जनकल्याण निष्पादनादि कार्यस्य उपपत्तेः तन्वभावेपि संकल्पगृहीत स्थूल शरीराद्युपकरणाभावेपि स्थूल शरीरादि उपकरणस्यापि अपेक्षा नास्ति, तथापि तत्सृष्टैः तैः उपकरणैः तच्चिकीर्षितस्य जनकल्याण निष्पादनादि कार्यस्य उपपत्तेः तस्य उपस्थितिः अपि नापेक्षिता, तथा जनकल्याणं मिथ्याकारकं कार्यं तत्र निष्पादितं भवति। अतः सशरीरः अपि कल्याणं कार्यं कर्तुं शक्नोति, अशरीरः अपि जनकल्याणं कार्यं कर्तुं एषः जीवः शक्नोति इत्यर्थः। स्वयं तानि सत्यसङ्कल्पोऽपि न सृजति एतद्दृढीकर्तुं सन्ध्यवदिति स्वप्नवदिति इत्यर्थः। कथम् एतद्भवति इति चेत् स्वप्नवत् सन्ध्ये सृष्टिर्भवति, तदानीम् एतादृशं शरीरादिकं सर्वं भवितव्यमिति न नियमः। शरीरमस्ति चेदपि कार्यं भवति, शरीरं नास्ति चेदपि कार्यं भवति। सन्ध्यसृष्टौ अनुभवः भवत्येव। इन्द्रियादिकं शरीरादिकम् अस्ति चेदेव तदानीं तत्र अनुभवो भवति इति न। तस्य कस्यापि परिभावः अनुभवः अपि नास्ति, परिज्ञानमेव नास्ति। यद्वस्थायां भवति सः सन्ध्यवती इति दृष्टान्तः, नाम स्वप्नवती इति दृष्टान्तः। यथा बद्धपुरुषस्य कृते स्वप्नः भवति तथा स्वप्ने स्वकर्मणः फलभोगार्थं स्वान्तर्यामिणा समर्पितोपकरणमात्रपरतया योजयति। अत्र उपकरणादिकं भवति चेदेव अनुभवं प्राप्नोति स्वप्ने इति न। अतः स्वान्तर्यामिणा समर्पित उपकरणमात्रपरतया अपि अनुभवं प्राप्नोति। यथा सन्ध्यो जाग्रत् सुषुप्त्योः सन्धिभवो यः स्वप्नसन्ध्यः सन्धिभवः सन्ध्यः जाग्रत् सुषुप्त्योः सन्धौ सन्ध्यां भवः मध्ये भवः इत्यर्थः। स्वप्नः जाग्रदवस्था सुषुप्त्यवस्था तयोः मध्ये आयाति। सन्धिभवः अतः सन्ध्यः सः स्वप्नः तत्र जातं स्वाप्न्यम् इत्यर्थः। सन्धिभवः यः स्वप्नः तत्र जातं यद्राज्याल्पसुखं तत्र सुखादिकं भुक्तं, राजसुखं भुक्तं तत्तु अल्पमेव। रथान् रथयोगान् पथसृजते इति भवति खलु। यथा राज्यसुख अल्पसुखं तस्य तत्सृष्टैः रथाद्युपकरणैरेव तस्य भोगोपपत्तिः। तत्सृष्टैः नाम तदानीं स्वप्नावस्थायां सृष्ट
रथादिकमस्ति खलु, रथयोग भोगादिकमस्ति खलु, रथपादादिकं मार्गादिकमस्ति खलु, तस्य भोगः भवति। तत्सृष्टैरेव उपकरणैः तदन्तर्भावरूपेणैव अनुभवः तत्कृते भवति। तद्वत् तन्वभावेऽपि अनुभवः भवति। तनुभवः भवेदेव इति न नियमः तेषां मुक्तात्मनां कृते। अतः सन्ध्यवदुपपत्तेः तस्य भोगोपपत्तिः न तु स्वसृष्टैः तद्वत् एतेषाम् उपपद्यते। भावे जाग्रद्वत् मुक्तेष्वेकान्तोपासनेन अपहतपाप्मद्यादिपश्यति। मुक्तः अयम् अपहतपाप्मा विजरो विवृत्तिर्विशोको विजिघत्सः सत्यकामः सत्यसङ्कल्पः इति गुणाष्टकविशिष्टः भवति। आविर्भूतगुणाष्टकविशिष्टः गुणाष्टकम् अस्ति खलु, अष्टभगवद्गुणाविर्भावः सत्यकामत्वं सत्यसङ्कल्पत्वं इत्यादिकं विजरत्वं विमृत्युत्वं। मृत्युः अपि अपगतो भवति, मृत्युर्नास्ति, जनिर्नास्ति। अतः भगवद्गुणाविर्भावः भगवद्गुण आविर्भावस्यैव अत्र मुक्तात्मनां कृते उपपादितत्वात् इतर तदीय गुणाविर्भावोपलक्षणत्वात् आविर्भूत अपारकारुण्यवशतया भगवद्गुण आविर्भावः गुणाष्टकमभूत् चेत् तदाधारेण तदन्येपि गुणाः एतस्मिन् नायान्ति। अतः इतरे गुणाः अपि उपलक्षणविधया अत्र आविर्भूताः एव भवन्ति। इतरेपि गुणाः आविर्भूताः भवन्ति। अतः यथा परमपुरुषः परमकरुणालुः तथा एषः मुक्तात्मापि परमकारुण्यशीलः भवति। परमकारुण्यशीलः भवति, अत एव सः जनकल्याणार्थम् अस्मन्मध्ये एव अवतरति। अस्मत्सदृश तन्वादिकम् अवाप्य नरनाड्यादिकं मांसपिण्डादिकम् एतत् सर्वमपि अवाप्य आयाति। परमवात्सल्यभावस्य विद्यमानत्वादेव आयाति, अन्यथा तु नायाति। परमकारुण्यवश्यतया भगवत्स्वरूपबोधनेन अनेकजननिश्रेयसं विधातुं भगवत्स्वरूपं बोधनीयं। तदर्थमागत्य अनेकेषां कृते निश्रेयसम् अनुग्राह्यं तदर्थमायाति। यः कश्चिन्मुक्तः तदादेशमन्तरापि परमपुरुषस्य आदेशानापि आगच्छति, तदादेशमन्तरापि आगच्छति, यथागतमपि आयाति। यदि कदाचित् ब्रह्मपुरात् इह इयासति, ब्रह्मपुरात् इह यातुम् इच्छति इयासति, तदा स्वसङ्कल्पादेव परमपुरुषस्य सङ्कल्पादपि भवति, परमपुरुषसङ्कल्पं विहाय स्वसङ्कल्पादपि भवति। स्वसृष्टदेवमनुष्य स्वेनैव सृष्टं भवति देहमनुष्यादिशरीरादिकं, तादृशशरीरादि उपकरणभावम् आवाप्य अङ्गीकृत्य जाग्रद्वत् जागरितावस्थायां बद्धपुरुषस्य स्वसम्पादित उपकरणैः, यथा जागृतावस्थायां स्वसम्पादित उपकरणैः एव अनुभवं प्राप्नोति, उपकरणैः भोगः यथा भवति, तथा मुक्तोपि स्वसृष्टस्थूलशरीराद्युपकरणैः स्वेनैव सृष्टं स्थूलशरीरादिकं तदवाप्य अत्र आयाति। अस्मन्मध्ये जनकल्याणार्थम् आयाति, तद्वारा भोगादिकमपि भुङ्क्ते, स्वसृष्टैरेव भुङ्क्ते।
स्वान्तर्यामिणा समर्पितोपकरणमात्रपरतया योजयति यत् मुक्तोपि स्वसृष्टस्थूलशरीराद्युपकरणैः स्वाश्रितजनार्पितान् स्वाश्रिताः ये जनाः वर्तन्ते तैः अर्पितान् एव भोगान् यथोचितं भुञ्जानः तेषां भगवत्स्वरूपबोधनाय तैर्मध्ये एव स्वस्वधर्मपथे तदुपासनपथे च प्रवर्तयन् तान् सर्वान् आश्रितान् तस्य तस्य यः धर्मः भवति तस्य तस्य यत् उपासनं भवति तन्मार्गे तत्पथि तान् प्रवर्तयन् प्रकर्षेण वर्तयन् यथा कथमपि भवद्भिः एवमेव भाव्यम् इति तान् तत्तत् कर्मानुगुणं तत्र तत्रैव प्रवर्तयन् मन्दं मन्दं तेभ्यः अपि एषः किं विदधाति निःश्रेयसं विदधाति निःश्रेयसं मोक्षम् अनुगृह्णाति किञ्चापेक्षमेकापेक्षम् केवलं परमपुरुषापेक्षः सन् एषः एतत् सर्वम् एतेषां कृते अनुगृह्णाति तावती परमकरुणाभूयिष्ठता एतस्य मुक्तात्मनः अपि परमपुरुषस्य संकल्पानुगुणमेव आयाति परन्तु स्वसंकल्पेन आगच्छति अथवा परमपुरुषस्य अनुमत्यनुगुणमेव अनुमतिः प्राप्तव्या इत्यपि न स्वयं तादृश अवस्थां प्राप्तवान् अनुमत्यादिकमपि न अवाप्तव्यं स्वतः गच्छति चेदपि स्वतन्त्ररूपेण तत् कर्तुं शक्नोति तत्र परमपुरुषस्य अनुग्रहः भवति यथा अस्मत्कृते एव गृहे अनुभव आधिक्यं भवति चेत् अनन्तरं वारं वारं पितुः अथवा ज्येष्ठस्य अनुमत्यादिकम् अवाप्तव्यं न भवति स्वतन्त्ररूपेण वयं कुर्मः चेदपि तदीय अनुग्रहः भवति तथा नाहं खल्वयमेवं सम्प्रत्यात्मानं जानात्यहमहमस्मीति नो एवेमानि भूतानि नाहं खल्वयमेवं सम्प्रत्यात्मानं जानाति अहमहमस्मीति स्वयं स्वात्मानम् अहमस्मि इत्येवं रूपेण सः न जानाति नो एव इमानि भूतानि एषः एवमस्ति सः एवमस्ति एतद्भूतमस्ति एतदपि न जानाति समानरूपेण सर्वेषां कृते तत्तत् कर्मानुगुणत्वेन रूपेण यत् विधातव्यं तत् स्पष्टरूपेण पूर्णरूपेण अनुग्रहबुद्ध्या अनुगृह्णाति यथा सुषुप्त्यवस्थायां वर्तते किमपि अहमस्मि इत्यपि न जानाति इमानि भूतानि वर्तन्ते इत्यपि न जानाति तथैव एषः भवति आत्मानम् अहं खलु इति न जानाति अहम् अहमस्मि इत्यपि न जानाति इमानि भूतानि एवं वर्तन्ते इत्येवं रूपेणापि न जानाति स्वापेक्षया भिन्नरूपेण एतान् आलोकयितुमपि नार्हति तत्र तरतमभावादिकमपि न आप्नोति न पश्यति अत एव अध्यात्मविदः ये भवन्ति एतस्मिन्नेव लोके तेपि सर्वत्र समानभावेनैव अनुदर्शनं कुर्वन्ति भेदभावं कर्तुमेव नार्हन्ति ते तादृशभेदभावादिकं संसारिपुरुषाणां कृते भवति ये परं स्वप्रारब्धकर्मानुगुणत्वेन रूपेण स्वार्थपराः सन्तः
षडूर्मिणः भवन्ति तेषां कृते तद्भवति। ये ते षडूर्मिरहिताः तत्तादृशाः सात्विकाः, अतः तेषां कृते तादृशः भावः एव न भवति। एतेभ्यो भूतेभ्यः समुत्थाय तान्येवानुविनश्यति न प्रेत्य समिज्ञास्ति। मरणे च अनया श्रुत्या तथैव तदाविष्कृतं हि एतेभ्यो भूतेभ्यो समुत्थाय तान्येव अनुविनश्यति न प्रेत्य समिज्ञास्ति। मुक्तः अयम्। अतः एतस्य कृते अनन्तरमपि काचन संज्ञा इत्येवं रूपेण न भवति। मरणे च अनया श्रुत्या तथैव तदाविष्कृतं हि ततो बद्धजीवविलक्षणतया अभिहितस्य मुक्तस्य मुक्तः अयम्। इदानीं एतेषां जनकल्याणार्थमत्र एवं रूपेण आविष्कृतः आगतः, एतैः उच्यमानं दीयमानं भोगादिकमेव भुङ्क्ते, तत्रापि भेदो न भवति। परन्तु मुक्तः अयं बद्धजीवविलक्षणः, अतः सुषुप्तिमरणयोः नाज्ञत्वादिकं किन्तु अविद्यारूपमलतिरोधानेन सुषुप्ति अवस्थायां वा भवेत् मरणावस्थायां वा भवेत् यत् अज्ञत्वम् आयाति तत् अविद्यामलतिरोधानेन नारायणोपासनेन च सर्वज्ञत्वादिगुणवैशिष्ट्यमस्ति। अतः तदीयन्तु सर्वज्ञत्वादिकं यदायाति तत् भगवत्सदृश भगवदनुगृहीतसर्वज्ञत्वमेव तेषां कृते भवति। बद्धानां कृते तु एवं नास्ति। एतेषां कृते किमर्थमेवम् इति चेत् अविद्यारूपमलतिरोधानम्, अविद्या नाम कर्म प्रारब्धकर्मरूपमलस्य सम्बन्धः एव नास्ति। अतः एतेषां तु यत् सर्वज्ञत्वं सत्यसङ्कल्पत्वम् इत्यादिकं वर्तते तत् गुणवैशिष्ट्यं नारायण उपासनाधारितं भवति। अतः न मुक्तात्मनि ज्ञानादिनिषेधसम्भवः। अतः मुक्तात्मा इति चेत् तस्मिन् ज्ञानादिकं न भवति इति न वक्तुमेव शक्यते। तदीयं ज्ञानादिकं मिथ्याकारकं परिमितम् इत्यपि वक्तुं न शक्यते। अतः न बाह्यं किञ्चन वेद नान्तरम् इत्यादि रूपेण कृतम् आक्षेपादिकम् एतस्य कृते न सम्भवत्येव। इत्थञ्च एतस्य मुक्तस्य व्यापकत्वं मिथ्याकारकं तु भवत्येव प्रदीपवत्। प्रदीपवदादेशस्तथा हि दर्शयति स्वाप्ये सम्पत्योरन्यतरापेक्षमाविष्कृतं हि तन्मभावे सन्ध्यवदुपपत्तेः भावे जाग्रद्वत् इति सूत्रचतुष्टयात्मकम् इदं प्रदीपाधिकरणं सम्पूर्णम्। अग्रे जगद्व्यापाराधिकरणं तदनन्तरमधिकरणद्वयं तत् अग्रिमे वर्गे आलोकयामः। जय श्री स्वामिनारायण। वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये।